सर्वेभ्यो नमस्कारः। अद्य कोयम्बत्तूरु मध्ये 7दिनाङ्कतः 9दिनाङ्कपर्यन्तम् अखिलभारतीय अधिवेशनमस्ति। तदर्थम् इदानीं रात्रौ इदानीं प्राप्तवन्तः कोयम्बत्तूरु। इदानीं कोयम्बत्तूरु आगतवन्तः कन्याकुमारी पुणे कन्याकुमारी एक्स्प्रेस् मध्ये। इदानीं समयः अभवत् 5:12 कलबुर्गितः प्रातःकाले अत्र यानमागतम्। अस्माकं कृते अमृति इति यानम् आगतम्। किमस्ति अमृत विश्वविद्यापीठम्। विद्यापीठं यानमस्ति एतद्। अत्र इदानीं प्राप्तवन्तः रात्रौ 1:30 अभवत्। एतद् वसिष्ठभवनमस्ति। इदानीं प्राप्तवन्तः अस्माकं वासस्थानं वसिष्ठभवनम्। एतदस्ति अस्माकं वासस्थानम्। इदानीं प्राप्तवन्तः। विशिष्टभवनम् प्राप्तवन्तः। अस्ति वासस्थानम्। अस्माकं कृते सेकेण्ड् फ्लोर् मध्ये अस्ति। अस्माकं H301 अस्ति। ये 314 कुत्र अस्ति न जानीमः। एतदस्ति एतत् पश्यामः। एतद् अस्माकं प्रकोष्ठः H301। एतदेव एकम् 1,300 अस्माकं प्रकोष्ठः। आम्, द्वयमस्ति।